ध्येयमन्त्रं वदामः। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरं संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरं संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरं वन्दे संस्कृतमातरम्। इदानीम् अस्माकं पाठः अस्ति 15 पाठः। बाणभूषणसंवादः। अत्र विषयः अस्ति कर्मणि शानच् इति। यथा शत्रुप्रत्ययं शानच् प्रत्ययं च ज्ञातवन्तः। वर्तमानार्थम् अथवा कर्तृपदस्य क्रियाविशेषणम् इति वयं वदामः। तादृशं भवति शत्रु एवं शानच्। यथा बालकः गच्छन् अस्ति इति वाक्यं, तत्र बालकः अधुना गमनं कुर्वन् अस्ति इति वर्तमानार्थं बोधयति। तदेव गमनं बालकस्य विशेषणं वेळुतुन्नटुवंटि बालकुडु इति अर्थं शत्रुप्रत्ययस्य। समानं शानच् प्रत्ययस्य। शत्रुप्रत्ययः परस्मैपदी धातूनां भवति, शानच् प्रत्ययः आत्मनेपदी धातूनां भवति। उभयपदी धातूनां शत्रुप्रत्ययोपि भवति, शानच् प्रत्ययोपि भवति इति वयं ज्ञातवन्तः। इदानीं यः कर्मणि प्रयोगः अस्ति, बालकः श्लोकं लिखति, बालकेन श्लोकः लिख्यते इति वाक्ये शत्रुप्रत्ययस्य प्रयोगः भवति। श्लोकं लिखन् बालकः, श्लोकं रचिस्तुन्नटुवंटि बालकुडु इति वाक्यं। श्लोकं लिखन् बालकः इति तदेव वाक्यं कर्मणि अहं वदामि, बालकेन श्लोकः लिख्यते। तर्हि लिख्यते इति कर्मणि प्रयोगे अस्ति, तत्र शत्रुप्रत्ययः भवितुं नार्हति। यतः लिख्यते इति परस्मैपदी धातुः अपि आत्मनेपदित्वं प्राप्नोति। अतः तत्र शत्रुस्थाने शानच् भवति, किन्तु तत् शानच् कर्मणि शानच् कर्मार्थं बोधयति। यथा बालकः लिखन् अस्ति अथवा श्लोकं लिखन् बालकः इति कर्तरि। बालकेन श्लोकः लिख्यते इति वाक्ये लिख्यते इति लिख्यमानः। कः लिख्यमानः? श्लोकः लिख्यमानः अस्ति। केन? बालकेन। तर्हि बालकेन श्लोकः लिख्यमानः अस्ति इति लिख्यमानः इति क्रियापदं कर्म बोधयति, श्लोकं बोधयति। तदेव कर्मणि शानच्। तदेव वयम् एकवारम् एतेन पाठेन पठामः। प्रकृतेः क्रियमाणानि गुणैः कर्माणि सर्वशः अहंकार विमूढात्मा कर्ताहमिति मन्यते। प्रकृति द्वारा यानि कार्याणि क्रियमाणानि सन्ति, तानि सः किं कुर्वन् अस्ति? अहमेव कर्ता अस्मि एतस्य, मम कारणेनैव इदं जायमानमस्ति इति अहंकारं चिन्तयति। अहम् अस्मि इति भावः। अत्र क्रियमाणानि कानि? कर्माणि। कर्माणि इति सर्वदा कर्मपदं भवति। अत्र చేయబడుతున్నటువంటి పనులు, పని सर्वदा कर्म भवति। अतः कर्माणि इति पदं कर्म बोधयति क्रियमाणानि इति शानजन्तं पदं। प्रकृति द्वारा చేయబడుతున్నటువంటి పనులు इति वाक्यं। प्रकृति చేయబడుతూ ఉన్నది, పని చేయబడుతూ ఉన్నది इति वाक्यं भिन्नम् अर्थं बोधयति। भावः यद्यपि समानः, तत्र कुर्वन् अस्ति बालकः इति कर्ता, क्रियते इति कर्म, तत्र आना इति योजनीयं। क्रियमाणं कार्यं, क्रियमाणानि
कार्याणि अथवा कर्माणि इति भवति। अग्रे न हन्यते हन्यमाने शरीरे, शरीरं बाणेन हन्यते अथवा शरीरं खड्गेन हन्यते। खड्गमत्र उपकरणमस्ति, कर्तृपदं नास्ति। शत्रुणा, मित्रेण, रामेण, कृष्णेन एतानि सर्वाणि कर्तृपदानि सन्ति। रामेण बाणेन रामः रावणः हन्यते इति पदं स्वीकुर्वन्। हन्यते इति कर्मार्थं, तर्हि शरीरं कर्मपदं, तम् अर्थमेव बोधयति हन्यमाने शरीरे। न हन्यते, आत्मा न हन्यते एतस्मिन् हन्यमाने शरीरे इति वाक्यं। बुद्धेर्भेदं धृतेश्चैव गुणतस्त्रिविधं शृणु। प्रोच्यमानं मया, हे अर्जुन, मया ఉచ్యమానం శృణు, నా చేత చెప్పబడుతున్నటువంటి వాక్యాలు సిద్ధాంతాలు విను ఇది వాక్యం. కిం శ్రోతవ్యం? ప్రోచ్యమానం శృణు. అత్ర ప్రోచ్యమానం కర్మపదం. కేన ప్రోచ్యమానం? మయా ప్రోచ్యమానం భవాన్ శృణు ఇది వాక్యం అస్తి. అత్ర ఏతేషు ముద్రితేషు పదేషు कर्मणि शानच् प्रत्ययस्य प्रयोगः कृतः अस्ति. वयम् अधुना तस्य ज्ञानं प्राप्नुवाम. एतत् सम्भाषणं सावधानम् उच्चैः पठत. एतावत्पर्यन्तं वयं गतकक्षायां पठितवन्तः, अतः अधिकं विवरणं न वदामि. चक्रवर्तिनः हर्षवर्धनस्य आस्थाने स्थितः बाणभट्टः. बाणभट्टः इति महान् कविः. कादम्बरी इति ग्रन्थं सः रचितवान्. संस्कृतभाषायाः सुप्रसिद्धः गद्यकविः. कादम्बरी इति गद्यकाव्यं, तस्य लेखकः. तेन प्रणीतं कादम्बरी हर्षचरितम् इति काव्यद्वयं संस्कृतगद्यसाहित्ये नितरां विख्यातम्. तत्रापि कादम्बरी बाणस्य कीर्तिम् अजरामराम् अकरोत्. जरा इत्युक्ते मुसलितनम्. अजरम् इत्युक्ते सर्वदा, यद्यपि सः वयसा अजरः भवति किन्तु अजरः जातः, नाम सर्वदा नूतनयौवनं प्राप्तवान् अस्ति. एवमेव अमरत्वम्, अजरत्वम् अमरत्वं च प्राप्नोत्. मुसलितनमु मरणमु लेकुंडा चेसिंदि. नाम अद्यापि वयं तं तादृशकविरूपमेव पश्यामः यस्मिन् समये सः कादम्बरीं रचितवान्. तादृशं स्थानं प्राप्नोत् इति वक्तुम् अजरामरां स्थितिं प्राप्नोत् इति अर्थः अस्ति. जरत्वम् इत्युक्ते उक्तवान् खलु वार्धक्यम्, अमरत्वं नाम मरणराहित्यं. कादम्बर्याः पूर्वभागः तेन रचितः, ततः सः दिवङ्गतः. तस्य पुत्रः भूषणभट्टः तस्य अग्रिमं भागं लिखित्वा पित्रा उद्दिष्टं काव्यं समापितवान्. पिता सङ्कल्पं कृतवान्, उद्दिष्टम् इत्युक्ते सङ्कल्पं कृतवान्, मया एतत् काव्यं लेखनीयम् इति. तेन उद्दिष्टं कार्यम् एषः समापितवान्. तयोः पितापुत्रयोः संवादः अत्र अस्ति. एकवारं तयोः मध्ये संवादः, काल्पनिकः संवादः अत्र पश्यन्तु. भूषणभट्टः पुत्रः पृच्छति बाणभट्टं, ताता, हे पितः, भवता किं लिख्यमानमस्ति? भवान् किं लिखन् अस्ति इति कर्तरि, शत्रुप्रत्ययः. भवता किं लिख्यते इति वाक्यस्य भवता किं लिख्यमानम् अस्ति, नाम भवता किं काव्यं, किं पत्रं, किं पद्यं लिख्यमानम् अस्ति इति तात्पर्यम्. बाणभट्टः वदति, वत्स, हे पुत्र, मया कादम्बरी नामको ग्रन्थः लिख्यमानः अस्ति. प्रथमपदे वाक्ये नपुंसकलिङ्गे अस्ति, द्वितीयवाक्ये पुंलिङ्गे अस्ति. किमर्थं कोऽपि वक्तुं शक्नोति? द्वितीयवाक्ये पुंलिङ्गे अस्ति, प्रथमवाक्ये पुंलिङ्गे भवतु. किमर्थं नपुंसकलिङ्गे दत्तं?
काव्यं काव्यं पद्यं भावे प्रयोगमस्ति यत्र कर्मपदं न भवति किं वाक्ये भावे प्रयोगं न न किम् एमिति अस्ति शृण्वन्तु सर्वे वाक्ये कर्तरि कर्मणि भावे प्रयोगाः सन्ति भावे प्रयोगः अकर्मकधातूनामेव लिखति इति सकर्मकधातु अतः भावे प्रयोगः नास्ति तर्हि वाक्ये कर्मपदं नास्ति चेत् इत्युक्ते कर्मपदं यद्यपि नास्ति कर्मपदं मनसि निधाय वयं वाक्यरचनां कुर्मः तत्र कविता इति उक्तमस्ति चेत् लिख्यमाना इति वदामः काव्यम् इत्युक्ते नपुंसकलिङ्गे लिखामः यदि स्पष्टता अस्ति यत्र स्पष्टता नास्ति कर्मपदं नास्ति तर्हि नपुंसकलिङ्ग एकवचने प्रयोगः करणीयः इति नियमः अथवा लकारं स्वीकुर्मः चेत् प्रथमपुरुष एकवचने लेखनीयं यद्यपि अहं 10 श्लोकान् लिखामि श्लोकशब्दः पुंलिङ्गे बहुवचने च अस्ति यदि श्लोकशब्दः वाक्ये नास्ति मम स्पष्टता नास्ति तर्हि भवान् भवता किं लिख्यते इति प्रथमपुरुष एकवचनं पर्याप्तं मया श्लोकाः लिख्यन्ते इति यद्यपि उत्तरमस्ति किन्तु प्रश्नः यत्र निर्दिष्टकर्मपदं नास्ति तत्र नपुंसकलिङ्ग एकवचनम् अथवा प्रथमपुरुष एकवचनप्रयोगः इति कश्चन सिद्धान्तः तदनुसारं प्रथमवाक्ये कर्मपदं नास्ति अतः पुंलिङ्गे वा स्त्रीलिङ्गे वा नपुंसकलिङ्गे वा इति प्रश्नः आगच्छति तस्य एकमेव उत्तरं यत्र कर्मपदं नास्ति नपुंसकलिङ्ग एकवचने कुर्मः शत्रु शान च क्तप्रत्ययेषु यदि लकारः अस्ति प्रथमपुरुष एकवचने करणीयम् इति नियमः आवश्यकं चेत् लिखन्तु कुत्रचित् इदानीं पिता वदन् अस्ति स्वयं सः ग्रन्थं लिखन् अस्ति अतः वत्सा एतदेव कर्तरि चेत् कथं भवति इति पश्यन्तु वत्सा अहं कादम्बरीनामकं ग्रन्थं लिखन् अस्मि इति एतदेव कर्मणि प्रयोगे अस्ति वत्सा मया कादम्बरीनामको ग्रन्थः लिख्यमानः अस्ति लिखन् इति शत्रु कर्तृर्थं बोधयति लिख्यमानः इति शान च अत्र कर्मार्थं बोधयति मया कादम्बरीनामकः ग्रन्थः लिख्यमानः अस्ति इति वाक्यं तदेव लिख्यते इति सामान्यवाक्यं मया कादम्बरीनामको ग्रन्थः लिख्यते लिख्यते स्थाने शत्रुप्रत्ययं स्थाने शानच् कुर्मः लिख्यमानः इति वाक्यं कर्मणि वाक्यस्येव केवलं लट्लकारस्य स्थाने शानच् प्रत्ययस्य प्रयोगः इदानीं भूषणभट्टः पृच्छति का कथा तत्र सः ग्रन्थः अस्ति ग्रन्थे मुख्यकथा का अस्ति इति पृच्छति तदा बाणभट्टः वदति मया याः कथाः कथ्यमानाः आसन् अत्र बहुवचने विसर्गस्य लोपः विसर्गसन्धि मया याः कथाः कथ्यमानाः आसन् ताः त्वं जानासि एव तासु अन्यतमा इदानीं काव्यरूपेण प्रतिपाद्यमाना अस्ति अहं कादम्बरीग्रन्थे बह्वीनां कथानां सङ्ग्रहं करोमि ताः सर्वाः कथाः भवान् जानाति एव तत्र एकां कथाम् अहम् अत्र मुख्यरूपेण प्रतिपादयन् अस्मि इति अत्र प्रथमवाक्ये अपि शानच् अस्ति कर्मणि द्वितीयवाक्ये अपि शानच् अस्ति कथम् इति पश्यन्तु अहं याः कथाः कथयन् अस्मि ताः त्वं जानासि एव एतत् कर्तरि कथयन् इति कर्तरि शत्रुप्रत्ययः मया याः कथाः कथ्यन्ते ताः त्वं जानासि एव एतदस्ति कर्मणि प्रयोगः कथ्यन्ते इति स्थाने कथ्यमानाः इति एकमेव पदं परिवर्तयामः मया याः कथाः कथ्यमानाः आसन् ताः त्वं जानासि एव प्रयोगं जागरूकतया पश्यन्तु द्वितीयवाक्यमपि पुनः वदामि
तासु अन्यतमा इदानीं काव्यरूपेण प्रतिपाद्यमाना अस्ति मया। एतद् कर्तरि वदामि। तासु अन्यतमाम् इदानीं काव्यरूपेण प्रतिपादयामि अहं प्रतिपादयामि। एतत् सामान्यं वाक्यं लट् लकारे। लट् लकारस्य वयं किं कुर्मः? शत्रुमध्ये चिन्तयामः। तासु अन्यतमाम् इदानीं काव्यरूपेण प्रतिपादयन् अस्मि, शत्रुवाक्यम्। इदानीं कर्मणि वाक्यमस्य अत्र स्पष्टमस्ति। तासु अन्यतमा इदानीं काव्यरूपेण प्रतिपाद्यते मया। कर्मणि प्रयोगः। प्रतिपाद्यते इति स्थाने प्रतिपाद्यमाना अस्ति इति शानच्, कर्मणि शानच् इति प्रयोगः। अत्र अहं यद् वदन्नस्मि तद् अवगम्यते खलु? महोदय, प्रसाद महोदय वदतु। सः कुत्र गतः? सः दिवं गतः। तत् पृथक् किमर्थं न लिखितं तत्र? कुत्र? स दिवं गतः। कुत्र कुत्र? अच्छा, दिवङ्गतः इति वा? सः दिवं गतः। सम्यक्, उत्तमः प्रश्नः। तत्र दिवङ्गतः इत्यत्रापि समासः अस्ति। सः समासः मध्यमे द्वितीयविभक्तेः लोपः न भवति इति विशेषसमासः सः अस्ति। तद्वयं पठितवन्तः। दिवङ्गतः एकमेव पदं, समस्तं पदं। मृतः इत्यर्थे दिवङ्गतः इति पदम् एकमेव पदमस्ति। दिवं नाम स्वर्गं गतवान् इति वाक्यप्रयोगः, किन्तु अत्र समासः अस्ति। धन्यवादः। विशेषपदं तद्वयं न पठितवन्तः, विशेषसमासः तत्र। अन्यः कोऽपि प्रश्नः अस्ति? अस्तु, तर्हि भवन्तः अवगच्छन्ति। इतः परमहं किञ्चित् वाक्यं वदन् अग्रे गच्छामि। भूषणभट्टः वदति कानि मुख्यपात्राणि तत्र, यथा रामायणे रामः, सीता, रावणः, लक्ष्मणः, आञ्जनेयः इति पात्रधारिणः सन्ति, मुख्यपात्राणि सन्ति। क्यारेक्टर्स्, एक्टर् नास्ति क्यारेक्टर्। पात्रधारी इत्युक्ते एक्टर्, पात्रम् इत्युक्ते क्यारेक्टर्। कानि सन्ति इति सः पृच्छति। गन्धर्वराजपुत्री महाश्वेता, तस्याः प्रियकरः प्रियः पुण्डरीकः, राजकुमारः चन्द्रापीडः, तेन सदा स्मर्यमाणा कादम्बरी नाम गन्धर्वकन्या च, एते अत्र मुख्यभूमिकां वहन्ति। सामान्यं वाक्यम्। अत्र तेन सदा स्मर्यमाणा कादम्बरी, सः सर्वदा कादम्बरीं स्मरति इति वाक्यं। तदेव किञ्चित् कर्मणि कर्तरि कुर्मः चेत्, शत्रु कुर्मः चेत्, सः सर्वदा कादम्बरीं स्मरन् भवति शत्रु। इदानीं कर्मणि कुर्मः चेत् तेन कादम्बरी सर्वदा स्मर्यते। स्मर्यते स्थाने कादम्बरी स्त्रीलिङ्गे अस्ति, अतः स्मर्यमाणा, तेन सदा स्मर्यमाणा कादम्बरी इति वाक्यप्रयोगः। अग्रे भूषणभट्टः वदति तात भवता क्रियमाणे महाकार्ये अहं किं साहाय्यं करवाणि? भवान् यत् महत् कार्यं करोति तत्र अहं किं करवाणि इति कर्तरि। भवान् यत् मुख्यं महत् कार्यं कुर्वन् अस्ति तत्र अहं किं साहाय्यं करवाणि इति शत्रुवाक्यं। कर्तरि कर्मणि भवता महत् कार्यं क्रियते, तत्र अहं किं करवाणि इति। महत् कार्यं तस्य क्रियमाणं, भवता यत् महत् कार्यं क्रियमाणम् अस्ति इति, तत्र अहं किं साहाय्यं करोमि इत्यत्र आधाररूपेण सप्तमी, अतः क्रियमाणे महत् कार्ये महाकार्ये अहं किं साहाय्यं करवाणि इति वाक्यम्। एवं कुरु, तर्हि भवान् कर्तुम् इच्छति, एवं करोतु। अहं कथयामि, मया कथ्यमानं सर्वं त्वं लिख।
अहं यत् कथयामि तत्सर्वं भवान् लिखतु। अहं यत् कथयन् भवामि तत्सर्वं लिखतु शत्रु। मया यत् कथ्यते तत्सर्वं भवान् लिखतु। मया कथ्यमानं सर्वं भवान् त्वं लिख इति वाक्यप्रयोगः चतुष्टयम्। अग्रे अहम् इतः परं तथा अनुवादं न करोमि, भवन्तः स्वयं चिन्तयन्तु। एवमस्तु, भवता निर्दिश्यमानं कार्यम् अवश्यं मया क्रियते। अहं करोमि। किं कार्यं करोमि? भवता निर्दिश्यमानं, भवान् यत् निर्दिशति तत् करोमि इति कर्तरिवाक्यम्। अस्य काव्यस्य वैशिष्ट्यं किम् इति प्रश्नः। तदा बाणभट्टः वदति, पात्रचित्रणे, वर्णने, शब्दप्रयोगे च महत् वैशिष्ट्यं वर्तते। सामान्यपद्यकाव्यम् अथवा सामान्यकाव्यम् इव न भवति, विशिष्टमस्ति। अत्र मया सृज्यमानानि पात्राणि लोके चिरकालं स्थास्यन्ति। अहं यत् सृजामि, దేనైతే నేను సృష్టిస్తున్నానో అది ఇది కర్తరి. మయా సృజ్యమానం పాత్రం, ఏకవచనే మయా సృజ్యమానాని పాత్రాణి లోకే చిరకాలం స్థాస్యంతి. మయా క్రియమాణం వర్ణనం కావ్యప్రపంచే మమ శాశ్వతం స్థానం కల్పయిష్యతి. అహం యత్ కార్యం కరోమి అథవా యత్ వర్ణనం కరోమి తత్ కావ్యప్రపంచే मम कृते शाश्वतं स्थानं कल्पयति. तदेव कर्मणि मया क्रियमाणं वर्णनं काव्यरचना शाश्वतं स्थानं कल्पयिष्यति. अग्रिमवाक्यं, मया प्रयुज्यमाना च भाषा आदर्शगद्यरूपा भविष्यति. इतः परं तत्र कर्तृपदं नास्ति, अस्माभिः कल्पनीया अस्ति. मया प्रयुज्यमाना च भाषा आदर्शगद्यरूपापि भविष्यति इति सः किं वदामः तथा दृढम् आत्मनः विश्वासं प्रदर्शयति. इदानीमपि संस्कृतगद्यम् इत्युक्ते बाणभट्टस्य कादम्बरीमेव स्मरन्ति लोके संस्कृतजनाः. तथा विशिष्टं काव्यं तत्. अग्रे पुत्रः पृच्छति, भवता उच्यमानं यदि शृणोमि तर्हि कदा तं ग्रन्थं पठेयम् इति उत्कण्ठा भवति मम. यदा वर्णनं करोति काव्यस्य विषये, काव्ये पात्राणि एवं भवन्ति, कथा एवं भवति, वर्णनम् एवं भवति, गद्यस्य शैली एवं भवति, तत्र भाषा एवं भवति इति यदा तस्य यथा वयं रसगोलकं खादामः, खादनात् पूर्वं रसगोलकं मृदु भवति, मधुरं भवति, तत्र एते गुणाः भवन्ति. यदि वर्णनं क्रियते केनचित्, यथा अस्माकं खादितुम् इच्छा जागर्ति, तथैव पुत्रः वदति, भवान् यद् वदन् अस्ति तत् श्रुत्वा मम अत्यन्तम् उत्कण्ठा उत्साहः जायमानः अस्ति. किं कदा अहं तद् ग्रन्थं पठिष्यामि, अद्यैव पठितुं मम इच्छा अस्ति इति सः स्वकीय उत्कण्ठां श्रावितवान् अस्ति. तदा बाणभट्टः वदति, काव्यप्रियः चक्रवर्ती श्रीहर्षः अपि मया लिख्यमानस्य अस्य ग्रन्थस्य विषये मध्ये मध्ये पृच्छां करोति. पृच्छां इत्युक्ते प्रश्नं करोति इत्यर्थः. अत्यन्तं साहित्यप्रियः आसीत् हर्षः. तस्य आस्थाने बहवः कवयः आसन्. सः स्वयं बहूनि काव्यानि रचितवान् इति लोके प्रसिद्धिः. तादृशः चक्रवर्ती श्रीहर्षः काव्यप्रियः मया इत्युक्ते बाणभट्टेन लिख्यमानस्य अस्य ग्रन्थस्य विषये मध्ये मध्ये प्रश्नं करोति. अग्रे भूषणभट्टः वदति, चक्रवर्तिना एवं सत्क्रियमाणस्य भवतः विषये वर्धते ममायम् आदरः. स्वयं चक्रवर्ती अपि सत्कारं करोति. कस्य? भवतः, बाणभट्टस्य. चक्रवर्ती यदा गृहे सामान्यतया लोके जनाः उत्तमः उत्तमः इति वदन्ति, आदरः भवत्येव श्रद्धा. किन्तु साक्षात् चक्रवर्ती आगत्य यस्य सम्माननं करोति सः अस्माकं गृहे भवति, तस्य उपरि अस्माकम् इतोपि श्रद्धा, भक्तिभावः, आदरः च वर्धते.
तत् पुत्रः वदति चक्रवर्तिना एवं सत्क्रियमाणस्य भवतः विषये मम आदरः अयम् इतोपि वर्धते इति सः वदति। अग्रे बाणभट्टः वदति त्वमपि अत्र सत्क्रियते इति सत्करोति इति कर्तरि, सत्कुर्वन् इति शत्रु, सत्क्रियते इति कर्मणि, सत्क्रियमाणः इति कर्मणि शानच् इति प्रयोगः। त्वमपि तथा प्रतिभावान् असि, यत् काव्यप्रियैः सर्वदा प्रशस्यमानः भवसि। भवानपि उत्तमज्ञानी अस्ति, प्रतिभा अस्ति भवतः। भवानपि काव्यं लेखितुं समर्थः अस्ति। यदि भवानपि काव्यं लेखिष्यति अग्रे आशीर्वादं ददाति पुत्रस्य, किं काव्यप्रियैः सर्वदा प्रशस्यमानः भवसि, काव्यप्रियाः भवतः प्रशंसां करिष्यन्ति इति कर्तरिप्रयोगः। काव्यप्रियैः भवान् प्रशस्यमानः भवति, त्वं प्रशस्यमानः भवसि इति प्रशंसति इति कर्म सामान्यधातुः। प्रशंसन् इति शत्रु, प्रशस्यते इति कर्मणि, प्रशस्यमानः इति कर्मणि शानच्। अन्तिमवाक्यं द्वयं भावयामि यत् मया ध्यायमानः महाकालः मां तथा अनुग्रहीष्यति। अहं यस्य ध्यानं करोमि सः महाकालः अस्ति। महाकालं ध्यायते, महाकालः ध्यायते इति कर्मणि। ध्याति इति सामान्यकर्तरिप्रयोगः। मया ध्यायमानः महाकालः माम् आशीर्वादेन अनुग्रहीष्यति इति स्वयं भूषणभट्टः अपि भगवतः स्मरणं करोति। बाणभट्टः वदति कः संशयः? अरे अत्र भवतः प्रश्नः किमर्थं? भक्तैः अर्च्यमानः देवः किं न दास्यति? सः किं न ददाति? सर्वं ददाति। अवहितचित्तो भव, भगवन्तं शृणु भगवन्तं शम्भुं स्तुवः। अवहितचित्तो भव नाम अनन्यचित्तः, नाम एकस्मिन्नेव श्रद्धावान् भवति एतस्मिन् कार्ये इति। अवहितचित्तं नाम వేర్వేరు అంశాల మీద దృష్టి పెట్టినవాడు. అవహితం నామ ఏకచిత్తః భవ, భవాన్ ఆగచ్చతు ఆవాం ద్వౌ భగవంతం శంభుం స్తువః, స్తోత్రం కుర్వః ఇది. నమస్తుంగశిరశ్చుంబి చంద్రచామరచారవే त्रैलोक्यनगरारम्भ मूलस्तंभाय शंभवे. तस्य अर्थवतः लिखितमस्ति पश्यन्तु. उन्नते शिरसि स्थितेन चन्द्ररूपेण चामरेण यः सुन्दरः अस्ति. शिवः कथं भवति? चन्द्रः अस्ति. चन्द्रः कुत्र भवति? शिवस्य शिरसि तिष्ठति. कीदृशस्थाने? उन्नते स्थाने. शिरः अति उन्नतस्थाने अस्ति. कैलासपर्वतं तस्य उपरि शिवः, तस्य शिरः, तस्य उपरि चन्द्रः. तर्हि उन्नते शिरसि यः चन्द्रः अस्ति सः कीदृशः अस्ति इत्युक्ते चामरसदृशः. छत्रचामरादयः भवन्ति. यद् वयं चामरेण भगवतः सेवां कुर्मः तादृशचामररूपेण चन्द्रः शिरसि स्थितः अस्ति. तदा अत्यन्तं शोभा भवति भगवतः शिवस्य. तादृशः शिवः अस्ति यः त्रैलोक्यरूपस्य नगरस्य, एतत् नगरमस्ति त्रैलोक्यरूपं, भूलोकः, भुवर्लोकः, अनन्तरं पाताळलोकः इति त्रयः लोकाः सन्ति इति चिन्तयन्तु. तत्र तादृशनगरस्य आरम्भकाले मूलस्तम्भः इव आचरति. यथा वयं आकाशे लिङ्गोद्भवस्य स्मरणं कुर्मः तादृशवातावरणं. नाम सः त्रयाणामपि లోకానాं మూలస్తంభः ఇవ, మూడు లోకాలకి కూడా మూలస్తంభములాగా నిలబడి ఉన్నాడు ఇది. తాదృశాయ పరమేశ్వరాయ
नमः इति नमः तुंग इत्युक्ते उन्नत तुंगशिरश्चुम्बितचन्द्रचामरचारवे चारुः इत्युक्ते सुन्दरः चारवे तादृश शिवाय त्रैलोक्यनगरारम्भ मूलस्तम्भाय शम्भवे इति श्लोकः प्रार्थना। अत्र कस्यापि प्रश्नः चेत् प्रष्टुं शक्नोति तावत्। महोदय श्लोकस्य प्रथम द्वितीयपाद एकपदमेव तत्र विग्रहवाक्यानि कानि भवन्ति इति कृपया वदतु महोदय। नमः इति अव्ययं पृथक् तुंग एतस्य किञ्चिदेकवारम् अग्रिमकक्षायां वदामि वा? आम् तुङ्गशिरः तुङ्गशिरः इत्यादि एकवारं तस्य विश्लेषणं करणीयं। यतः अन्वयः अपि भवेत् समासः अपि चारुसमासः भवेत् तदहम् अग्रिमकक्षायां पाठयिष्यामि अवश्यम्। अन्यप्रश्नः वदतु। अन्यैः सम्मानितो वा न वा निन्दितो वा पिता तु सर्वदा पुत्राय आदरणीयः एव भवेत् खलु। सत्यं सत्यं। किन्तु चक्रवर्तिना सम्मानितः अतः एव मम आदरः वर्धते, न सम्मानितः तु क्षयनं भवति, एतत् न शोभते इति दृश्यते। एवम् अत्र किञ्चित् वाक्यस्य भावं स्वीकुर्मः। तत्र किमस्ति चक्रवर्तिना सम्मानितः अतः भवतः उपरि आदरः अस्ति इति नास्ति। आदरः तु अस्ति एव, किन्तु साक्षात् इदानीं चिन्तयन्तु MLA सन्मानं कृतवान् तर्हि गर्वं किञ्चित् वर्तते। मुख्यमन्त्री सन्मानं कृतवान्, अस्माकं गृहजनः एव पिता वा भवतु पुत्रः वा भवतु, किं भवति तस्य उपरि किञ्चित् आदरः वर्धते, न तु आगच्छति, वर्धते। यदि राष्ट्रपतिसम्माननं प्राप्नोति, अरे मम पिता तत्र प्राप्तवान् इति सर्वत्र वदन्ति खलु पुत्राः, किञ्चित् भेदः अस्ति खलु। तादृशगर्वः इतोपि आनन्दस्य स्थायी वर्धिता अस्ति इति तत्र वर्धते इति प्रयोगः अस्ति। नाम आदरः तु अस्ति एव, पिता कविः अस्ति, आदरः अस्ति, काव्यं लिखति, भक्तिः अस्ति, तस्य सम्माननम् एकः पञ्चायती प्रधान् कृतवान्, किञ्चित् सम्माननं भवति, नगरमुख्यः कृतवान्, इतोपि भक्तिः श्रद्धा वर्धते। साक्षात् राष्ट्रपतिसम्माननं यदा पिता प्राप्नोति तर्हि तस्य इतोपि आनन्दस्य स्थायी इतोपि वर्धते इति तस्य भावः। धन्यवादः। अत्र वर्धते इति वाक्यं, न तु भवति इति। मम प्रश्न वर्धनस्य विषये एव। वर्धनं क्षयनम् एतत् सम्यक् न दृश्यते इति मम प्रश्नः। सम्यक् एव। क्षयः इत्युक्ते यदि पिता कुकर्म करोति तस्य उपरि दृष्टिः न्यूना भवति वा न वा? यथा गृहे पिता मद्यम् इत्यादिकं पिबति, तदानीं पुत्रः स्वयं चिन्तयति, आत्मन्यूनताभावं स्वीकरोति, मम पिता एतादृशं कार्यं करोति, बहिः न वदेत् कदाचित्, किन्तु मनसि सः भावः आगच्छति। तथैव पिता यदा उत्तमानि कार्याणि करोति तद्दृष्ट्वा पुत्रस्य आनन्दः इतोपि गर्वम् अथवा इतोपि उत्तमभावः वर्धन्ते प्रतिदिनं पितुः कार्याणि दृष्ट्वा इति। आम्, धन्यवादः। अस्तु, सम्यक् महोदय। अत्र सृज्यमानानि खलु महोदय, प्रथमं सृज्यति तदनन्तरं सृज्यन् सृज्यते सृज्यमानम् इति वा महोदय? सृजति इति लट् लकारः, सृजन् इति शत्रुप्रत्ययः कर्तरि, सृज्यते इति कर्मणि, तस्यैव सृज्यमानः इति प्रयोगः। उच्यते उच्यमानः, क्रियते क्रियमाणः, यकारपर्यन्तं तथैव तिष्ठति, मान योजनीयं सर्वत्र। लिख्यते लिख्य यकारपर्यन्तं तथैव तिष्ठति, मान योजनीयम् इति शानच् विषये। सृजति सृजतः सृजन्ति इति कर्तरिवाक्यम्। शानच् विषये वर्धते इति अस्ति, ते प्रत्ययं निष्कासयामः, वर्धमानः येधमानः इति लिखामः। कर्मणि शानच् अपि समानं, लिख्यते इति अस्ति, ते निष्कासयन्तु, मान योजयन्तु सर्वत्र। पुंलिङ्गे मानः, स्त्रीलिङ्गे माना, स्त्रीलिङ्गे मानम् इत्येव। प्रसाद महोदय किं? महोदय पृच्छां करोति, पदरूपं किं महोदय?
प्रथमविभक्तिं किं भवति रूपं कथं पृच्छति पृच्छतः पृच्छन्ति इति यः धातुः अस्ति तस्य भावार्थे प्रत्ययः भवति कप्रत्ययः पृच्छा आकारान्त स्त्रीलिङ्गशब्दः पृच्छा इति स्त्रीलिङ्गशब्दः यथा शाला पृच्छां करोति प्रश्नं करोति इति वाक्यं धन्यवादः మహోదయ కర్తరి కర్మణి రెండిట్లోనూ షానజ్ ప్రత్యయం వస్తుందా మహోదయ? వస్తుంది. ఎప్పుడు ఆ ధాతువు ఆత్మనేపది అయితే కర్తరిలోను షానచ్ వస్తుంది, కర్మణిలోను షానచ్ వస్తుంది. ఆ ధాతు పరస్మైపది అయినప్పుడు కర్తరిలో శత్రు, కర్మణిలో షానచ్. ఇది వ్యవస్థ. నిన్న మనం చెప్పుకున్నాం గత కక్ష క్లాసులో శత్రు ప్రత్యయము పరస్మైపది ధాతువులకు, షానచ్ ప్రత్యయము ఆత్మనేపది ధాతువులకు, ఉభయపది ధాతువులకు శత్రు ప్రత్యయము షానచ్ ప్రత్యయం కూడా వస్తుంది. ఇది వ్యవస్థ. ఇప్పుడు మనం రివర్స్ అవుతాం. షానచ్ ప్రత్యయం ఎక్కడ వస్తుంది అంటే ఆత్మనేపది ధాతువులకు, ఉభయపది ధాతువులకు వస్తుంది. కర్మణి ప్రయోగంలో పరస్మైపది అనేటువంటి వ్యవస్థే ఉండదు కాబట్టి అన్ని కర్మణి ప్రయోగాలలో కూడా షానచు మాత్రమే వస్తుంది, శత్రు ప్రత్యయము ఉండదు. కానీ ఆ ధాతు పరస్మైపది ఉండి కర్తరి ప్రయోగంలో ఉంటే అక్కడ శత్రు ప్రత్యయం చేయాలి. స్పష్టం వా? మహోదయ लिखति इति पदे लिखन् इत्येव भवति. वर्धति वर्धते वर्धमानः इत्येव भवति. किन्तु यदि अहं लिख्यते इति करोमि आत्मनेपदी तर्हि तत्र शत्रु भवितुं नार्हति, शानच् एव करणीयः. तर्हि लिख्यमान इत्येव पदं भवति, न तु शत्रुप्रत्ययरूपम्. स्पष्टं खलु? आं महोदय. भवतु. इदानीं वाक्यानि पश्यन्तु. भवता किं लिख्यमानमस्ति? मया काव्यं कादम्बरीनामकः ग्रन्थः लिख्यमानः अस्ति. मया कथाः कथ्यमानाः सन्ति. एतानि वाक्यानि किमर्थमस्ति इत्युक्ते कर्तृपदं तृतीयाविभक्तौ अस्ति. पश्यन्तु जागरूकतया. भवता मया त्वया अस्माभिः एतैः आरक्षकैः तत्र कर्तृपदमपि अस्ति, किन्तु कर्तृपदं तृतीयायाम् अस्ति. कर्मपदं प्रथमाविभक्तौ अस्ति. भवता किं लिख्यमानं, कथाः कथ्यमानाः, काव्यं प्रथमाविभक्ति एकवचनं, ध्रियमाणानि वस्त्राणि, नाटकं, चोरं. अच्छा, चोरः इति प्रथमायां भवति. पुनः तद् वाक्यं अन्यः पश्यन्नस्ति इति वाक्यं तदग्रे वदामि. इदानीं पश्यन्तु. भवता किं लिख्यमानमस्ति? मया कथाः कथ्यमानाः सन्ति, त्वया काव्यं विरच्यमानमस्ति, अस्माभिः वस्त्राणि ध्रियमाणानि सन्ति. कीदृशानि? स्वच्छानि, शुभ्रमयेन इति वाक्यम्. इत्युक्ते अस्माभिः स्वच्छानि वस्त्राणि अस्माभिः ध्रियमाणानि వస్త్రాన్ని స్వచ్ఛాని భవేయు. మనం ధరించేటువంటి వస్త్రములు స్వచ్ఛంగా శుభ్రంగా ఉండాలి. ఇది వాక్యస్య సామాన్య అనువాదः. ఏతైః అభినీయమానం నాటకం కేన రచితం. అత్ర వాక్యద్వయమస్తి. కేన రచితం ఇతి ప్రశ్నः, పునః నాటకస్య ఉపరి ప్రశ్నः. తత్ అన్యేన అభినీయమానం, వీరి చేత నటింపబడుతున్నటువంటి నాటకము ఎవరి చేత రాయబడినది. ఎవరు రచించారు అన్నప్పుడు కర్మపదం అయిపోతుంది అప్పుడు. కానీ ఎవరి చేత అన్నప్పుడు ఇది కూడా కర్మపదము ప్రథమ విభక్తిలోనే ఉన్నది. కానీ రెండవ దాంట్లో చూడండి, ఆరక్షకైః చోరः తాడ్యమానः అస్తి. ఏతదేకం వాక్యం. ఆరక్షకాः చోరం తాడయంతः సంతి కర్తరి. ఆరక్షకైः చోరः తాడ్యతే కర్మణి. तस्य शानि चेत् आरक्षकैः चोरः ताड्यमानः अस्ति. अहं तं चोरं दृष्टवान्, तर्हि अहं चोरम् अपश्यम् अथवा सः चोरम् अपश्यत्. अतडु दोङ्गं चूसाडु. सः कीदृशः चोरः? ताड्यमानः चोरः अस्ति. कमपश्यन्? चोरम् अपश्यन्. तस्य विशेषणं किं?
తాడ్యమానం చోరం తన్నులు తన్నులు తినబడుతున్నటువంటి ఇది వాక్యం. తాడ్యమానం చోరం కైః తాడ్యమానం చోరం అపశ్యన్ ఆరక్షకైః ఆరక్షకుల చేత తన్నబడుతున్నటువంటి దొంగను కర్మపదం ద్వితీయ అపశ్యత్ అంటే ఇక్కడ తాడ్యమానః ఆరక్షకः అన్నంత వరకు కర్మని ప్రయోగం. చోరం అపశ్యత్ అనేటువంటి వాక్యము మళ్ళీ కర్తరి ప్రయోగంలోకి వచ్చింది. అక్కడ చోరపదం కర్మపదం ద్వితీయ, దాని విశేషణము తాడ్యమానం అనేటువంటిది ద్వితీయ, కానీ దాని కర్తృపదం ఆరక్షకైః అనేటువంటి తృతీయలో ఉంటుంది. ఇది వాక్యరచన. అస్తు ఏతేషు వాక్యేషు అత్ర ఏతేషు వాక్యేషు ప్రశ్నः अस्ति वा कस्यापि? ఏతేషు వాక్యేషు స్థూలాక్షరైः ముద్రితాని శానచ్ ప్రత్యయాంతాని రూపాణి సంతి. అత్ర పంచవాక్యాनि సంతి, తత్ర శానచ్ ప్రత్యయः अस्ति. इतः पूर्वमपि शानच् प्रत्ययान्तान् शब्दान् वयं पठितवन्तः अस्मिन्नेव पाठे. अत्रापि पश्यन्तु, भवान् देवं प्रार्थयमानः अस्ति. एषः कीदृशः प्रयोगः? कर्तरि प्रयोगः. किन्तु शानच् प्रत्ययः किमर्थम् आगतः? आत्मनेपदी धातु. अत्र विद्यमानधातवः प्रार्थयते, वन्दते, सहते, वीक्षते, अधीते, एतानि सर्वाणि अपि आत्मनेपदी रूपाणि, आत्मनेपदी धातवः सन्ति. अतः अत्र कर्तरि शानच् अस्ति. एतानि वाक्यानि वयं गीतासोपान द्वितीयभागे पठितवन्तः. तदेकवारं स्मारयन् अस्ति. भवान् देवं प्रार्थयमानः अस्ति. भवान् अस्ति, कीदृशः अस्ति भवान्? प्रार्थयमानः. कं? देवं. शिष्याः सन्ति. शिष्याः कीदृशाः सन्ति? वन्दमानाः, नमस्करिस्तुन्नटुवंटि वारై उन्नारु. कं? गुरुं. वयं कष्टं सहमानाः भवेम. वयं भवेम, कीदृशाः भवेम? సహమానాః భవేమ. కష్టములను సహిస్తున్నటువంటి వారై ఉండెదము మనము. కర్త. కం? కష్టం సహమానాః భవేమ. శిశుః మాతరం వీక్షతే. తస్యైవ శానచ్ మాతరం వీక్షమాణः అస్తి పుత్రः శిశుः. ఛాత్రः గ్రంథం అధీతే. ఆత్మనేపది ధాతువు కర్తరి ప్రయోగः, తస్య శానచ్. छात्रः ग्रंथम अधीयानः अस्ति. एतेषु सर्वेषु कर्तरि प्रयोगः अस्ति इति निष्कास्य कर्तरि वाक्यं वदामि. जागरूकतया पश्यन्तु. भवान् देवं प्रार्थयते. भवान् देवं प्रार्थयमानः अस्ति అంటే తే అనేటువంటి తీసి మాన అనే యాడ్ చేయడం. శిష్యాः గురుం వందంతే. శిష్యాः గురుం వందమానాः సంతి. బహువచనం. वयं कष्टं सहामहे. सहते, सहेते, सहन्ते, सहे, सहावहे, सहामहे इति वाक्यं. वयं कष्टं सहामहे, वयं कष्टं सहमानाः भवेम. शिशुः मातरं वीक्षते. शिशुः मातरं वीक्षमाणः अस्ति. छात्रः ग्रन्थम् अधीते. छात्रः ग्रन्थम् अधीयानः अस्ति. एतानि वाक्यानि कर्तरि वाक्यानि सन्ति. परन्तु एतेषु सर्वेषु वाक्येषु कर्तरि प्रयोगः अस्ति. तन्नाम अत्र कर्तरि शानच् अस्ति. नाम अत्र कर्तरि यत् शानच् तदन्तानि पदानि अत्र प्रयुक्तानि सन्ति. तानि कर्तारं बोधयन्ति. सहमानः कः? के? वयं. वीक्षमाणः कः? शिशुः. అధీయానః కః? ఛాత్రः, నతు గ్రంథः. కర్మను చెప్పదు, కర్తని చెప్తుంది. కర్తరి ఇవ కర్మణి అపి శానచ్ ప్రత్యయో భవతి. అత్ర లిఖితమస్తి. కర్తరి ఇవ కర్మణి అపి శానచ్ ప్రత్యయः భవతి. అస్మిన్ పాఠే కర్మణి శానచ్ ప్రయుక్తः अस्ति. आत्मनेपदिभ्यः धातुभ्यः शानच् प्रत्ययः भवति इति वयं जानीमः एव.
स च कर्तरि इव वयं पूर्वं ज्ञातवन्तः। यथा कार्यक्रमः प्रवर्तते, तत्र शानच् कथं भवति? कार्यक्रमः प्रवर्तमानः अस्ति। शिशुः एधते, शानच् कथं भवति? शिशुः एधमानः अस्ति। लता कम्पते, शानच् कथं भवति? लता कम्पमाना अस्ति। छात्राः भाषन्ते, शानच् भवति छात्राः भाषमाणाः सन्ति। एतानि वाक्यानि कर्तरिवाक्यस्य शानच् प्रत्ययेन प्रयोगः। परस्मैपदिभ्यस्तु धातुभ्यः शत्रुप्रत्ययः भवति। एतदपि वयं पठितवन्तः। बालः धावन् अस्ति, बालकः धावति इति सामान्यं वाक्यं, बालः धावन् अस्ति। छात्राः पठन्ति, शत्रुछात्राः पठन्तः सन्ति। एतावत्पर्यन्तं वयं शत्रुशानच् विषये पठितवन्तः। परन्तु सर्वेभ्यः अपि सकर्मकधातुभ्यः कर्मणि शानच् प्रत्ययः भवति। अत्र कर्मणि भावे इति विषये स्पष्टम् उक्तवान्। कर्मणि भावे अनयोः मध्ये एकः एव भेदः। कर्मणि कर्मपदं मनसि निधाय प्रयोगः भवति, सः सकर्मकधातुभ्यः भवति। भावे प्रयोगः अकर्मकधातुभ्यः भवति, सर्वदा नपुंसकलिङ्ग एकवचने एव भवति इति वाक्यद्वयं। तर्हि अत्र बालः धावति इति अकर्मकधातुः, अतः बालेन धाव्यमानमस्ति इति वाक्यमेव कर्मपदं न भवति, सर्वदा नपुंसकलिङ्गम् इति वयं पठितवन्तः एव। इदानीं प्रकृतं पठामः। परस्मैपदिभ्यः अपि शानच्, धातुः मूलधातुः परस्मैपदी धातुः, किन्तु तत्रापि शानच् भवति कर्मणि प्रयोगे। यथा तेन फलम् आनीयते, सामान्यं वाक्यं, तेन फलम् आनीयते, ते निष्कासयामः, मान इति पदं योजयामः, तेन फलम् आनीयमानम् अस्ति। बालैः अभ्यासाः लिख्यन्ते इति सामान्यं कर्मणि प्रयोगवाक्यं। तत्र मा अन्ते निष्कासयन्तु, मान योजयन्तु। बालैः अभ्यासाः लिख्यमानाः सन्ति। भवद्भिः श्लोकाः गीयमानाः सन्ति, भवद्भिः श्लोकाः गीयन्ते। कर्मणि शानच् भवद्भिः श्लोकाः गीयमानाः सन्ति। सर्वैः कार्याणि क्रियन्ते, सर्वैः कार्याणि क्रियमाणानि भवन्तु इति कर्मणि प्रयोगस्य शानच् प्रत्यये वयं परिवर्तितवन्तः। परस्मैपदी धातुभ्यः एवं शानच् भवति, किन्तु आत्मनेपदिभ्यः मूलतः आत्मनेपदीरूपाणि, तर्हि तत्र द्विधा भवति, कर्तरि शानच्, कर्मणि शानच् इति भवति। परस्मैपदिभ्यः धातुभ्यः यः शानच् प्रत्ययः भवति सः कस्मिन् अर्थे भवति? कर्मणि, परस्मैपदी धातुभ्यः। यथा आनीयमानं लिख्यमानम् इति परस्मैपदी धातवः कर्मणि प्रयोगे भावे प्रयोगे च शानच् प्रत्ययः भवति, अतः कर्मणि शानच् भावे शानच् इति प्रयोगः। आत्मनेपदी धातुभ्यः कर्तरि अपि शानच् भवति, कर्मणि अपि शानच् भवति। यदि कर्तरि प्रयोगे अस्ति तद्वाक्यं, तत्र कर्तरि शानच्, बालः एधमानः अस्ति, बालः एधमानः अस्ति इति वाक्यं, तत्र कर्तरि शानच्। शिष्येण गुरुः वन्द्यते, कर्मणि प्रयोगः, तर्हि अत्र वन्द्यते स्थाने ते निष्कासनीयं, मान इति पदं योजनीयं, वन्द्यमानः अस्ति। शिष्येण गुरुः वन्द्यमानः अस्ति। भक्तैः देवः सेव्यते, भक्तैः देवः सेव्यमानः अस्ति। बिडालेन मूषिकः निरीक्ष्यते, निरीक्ष्यमाणः अस्ति। बिडालः मूषकं निरीक्षते इति कर्तरि, निरीक्ष्यते इति कर्मणि, निरीक्ष्यमाणः अस्ति। देशभक्तैः कष्टानि
सह्यमानानि तद्वाक्यं कथं भवति देशभक्ताः कष्टानि सहन्ते इति कर्तरि देशभक्तैः कष्टानि सह्यन्ते इति कर्मणि पुनः देशभक्तैः कष्टानि सह्यमानानि सन्ति इति कर्मणि शानच् प्रयोगः एतावत्पर्यन्तम् अवगतम् इति चिन्तयामि यदि प्रश्नः अस्ति प्रष्टुं शक्नोमि सन्देहः अस्ति अत्र प्रश्नः सन्देहः वदतु महोदय बालः पठन् निद्रां कृतवान् महोदय एकं वाक्यम् अहं स्वीकृतवती बालेन पठ्यं बालेन पठन् कास शानस् अहं परिवर्तनं करोति चेत् बालेन पठ्यमानं निद्रां कृतवान् अत्र कर्मपदं किमस्ति निद्रा निद्रां कृतवान् निद्रां చేశాడు पठ्यमानम् इत्यत्र कर्मपदं किम् చదివాడు బాలः నిద్రాం कृतवान् పఠ్యమానం బాలుడు చదువుతూ నిద్రపోయాడు పాఠం పఠ్యమానం పోయాడు इति कर्तरि प्रयोगः वा कर्मणि प्रयोगः कर्तरि प्रयोगम् अदे निद्रपोयाडु अनेदि तर्हि शानच् कथम् आगच्छति कर्मणि शानच् कर्तरि प्रयोगः खलु सः कृतः महोदय निद्रा कृता इति वक्तव्यं निद्रा क्रियमाणा इति वक्तव्यं पठता बालकेन पठन् इति तस्य साक्षात् बालकस्य विशेषणं जातमस्ति कर्मणि प्रयोगः नास्ति पठन् बालकः निद्रां करोति बालकेन निद्रा क्रियते तर्हि बालकेन निद्रा क्रियमाणा इति प्रयोगः भवति अस्माभिः स्पष्टं वाक्ये कर्तृपदं किं कर्मपदं किं क्रियापदं किम् इति प्रथमं लेखनीयम् इदानीं क्रियाद्वयं न स्वीकरोतु सद्यः भवती एकं क्रियापदं स्वीकृत्य वाक्यप्रयोगं करोतु यथा पठन् श्लोकं पठन् बालकः इति वाक्यं तस्य प्रयोगपरिवर्तनं करोतु बालकेन श्लोकः पठितः पठ्यमानः कर्मणिलमर्स्य पठ्यमानः कर्मणि एव खलु इदानीं तादृशं वाक्यं कर्तरि एकं स्वीकुर्वन्तु सर्वे कर्मणि वदन्तु फलं खादति बालकः अथवा रामः रामेण फलं खाद्यमानम् एवं प्रयोगः तादृशसामान्यकर्तरिवाक्यं स्वीकुर्वन्तु तस्य शत्रु कर्मणि अनन्तरं कर्मणि शानच् एवं चत्वारि वाक्यानि चिन्तयन्ति चेत् भवतां बुद्धौ आगच्छति महोदय प्रसाद महोदय वदतु कुत्र निरीक्ष्यमानः प्रयोक्तव्यं कुत्र प्रतीक्ष्यमानः प्रयोक्तव्यं कथं जानीमः प्रतीक्ष्य निरीक्षणं द्वयोः भेदः बहु नास्ति उपसर्गे एव भेदः वेट् चेयडं तेलुगुभाषायाम् अतः द्वयोः मध्ये उपसर्गे एव भेदः अर्थे बहु भेदः नास्ति निरीक्षप्रतीक्षयोः धन्यवादः इदानीं भवतः सामान्यवाक्यम् एकं स्वीकरोतु कर्ता कर्म क्रिया तस्य शत्रु अनन्तरं कर्मणि अनन्तरं कर्मणि शानच् एवं वाक्याभ्यासं कुर्वन्ति चेत् प्रथमं सरलं भवति यथा चित्रकारः चित्रं लिखति चित्रकारः चित्रं लिखन् अस्ति चित्रकारेण चित्रं लिख्यते चित्रकारेण लिख्यमानं चित्रं सुन्दरम् अस्ति एवं वाक्यानि लिखन्तु 5 वा 10 वाक्यानि स्वीकृत्य अद्य गृहकार्यरूपेण कर्तरिवाक्यं तस्य शत्रु पुनः कर्मणि वाक्यं तस्यैव कर्मणि शानच् एवं कुर्वन्ति चेत् भवताम् अभ्यासः सरलतया भवति स्पष्टं वा तथा कुर्वन्तु अद्य एकवारं 10 वाक्यानि अधिकं न 10 वाक्यानि स्वीकृत्य तस्य तथा अभ्यासं कुर्वन्तु किन्तु पाठः पठनीयः अस्ति మోదర్ 4 ఒకసారి చెప్పండి కర్తరిలో శత్రు కర్మణి रामः विद्यालयं गच्छति सामान्यं वाक्यं कर्ता कर्म क्रिया भवति इदानीम् एतस्य शत्रुप्रत्ययं कुर्वन्तु रामः विद्यालयं गच्छन् अस्ति
शत्रुप्रयोगः रामेण विद्यालयः गम्यते एतदस्ति कर्मणि प्रयोगः कर्मणि प्रयोग इदानीं कर्मणि शानच् वदतु भवानेव रामेण रामेण विद्यालयं गम्यमानं कर्मणि वाक्यं वदतु शानच् मास्तु एकवारम् अन्यं वदतु कृपया दश वदन्ति चेत् उत्तरं कोऽपि न प्राप्नोति रामः विद्यालयं गच्छन्नस्ति गच्छति इति वाक्यमस्ति खलु तस्य कर्मणि प्रयोगं वदतु प्रथमं रामेण रामेण विद्यालयं गम्यते विद्यालयः प्रथमाविभक्ति रामेण विद्यालयः गम्यते गम्यते इदानीं गम्यते स्थाने शानच् कृत्वा विशेषणं योजयतु रामेण विद्यालयं किञ्चित् स्थानं प्रयोजयति गम्यमानः विद्यालयः सुन्दरः प्राचीनः नूतनः किमपि विशेषणं योजयति अस्तु अस्तु रामेण गम्यमानः विद्यालयः सुन्दरः अस्ति सुन्दरः अस्ति विशालः अस्ति नूतनः अस्ति इति किमपि योजयति सम्यक् खलु एवं अस्तु। सामान्यवाक्यस्यैव शत्रु कर्मणि कर्मणि शानच् एवं कुर्वन्ति चेत् भवतामपि स्पष्टता भवति कुत्र कर्तरिप्रयोगः अस्ति कुत्र कर्मणि प्रयोगः अस्ति कुत्र शत्रुप्रयोगः कुत्र शानच् एतत् सर्वं भवतां स्पष्टता भवति अस्तु दशवाक्यानि लिखन्तु अधिकं न दशवाक्यानि यदि लिखन्ति भवतामेव स्पष्टता भविष्यति इदानीं वदन्तु मधु भगिनी वा कपि किमपि वदन्ती आसीत् प्रश्नः अस्ति वा कस्यापि अस्तु इदानीं पञ्चदशपाठस्य प्रथमः अभ्यासः अहं यदुक्तवान् सः एकविधः अभ्यासः तत्र एकमेव क्रियापदं भवति तस्य वाक्यरचनायां भवति इदानीं वाक्यद्वयस्य मेलनम् अत्र अस्ति पश्यन्तु जागरूकतया तेन विषयः उच्यते तं सर्वे शृण्वन्तु तेन विषयः उच्यते तं विषयं सर्वे शृण्वन्तु इति वाक्यं तर्हि तस्य वाक्यप्रयोगः कथं भवति पश्यन्तु तेन विषयं सर्वे शृण्वन्तु इति अत्र कर्मपदम् आनयन्तु द्वितीयवाक्ये तम् इति स्थाने विषयम् आनयन्तु अथवा इतोपि सरलं वदामि प्रथमं प्रथमवाक्यस्य शानच् प्रत्ययं कुर्मः तेन विषयः उच्यते तस्य शानच् कथं भवति तेन उच्यमानः विषयः अत्र सर्वत्रापि प्रथमवाक्यस्यैव वयं शानच् कुर्मः तेन विषयः उच्यते इत्यस्य शानच् कथं भवति तेन उच्यमानः विषयः अग्रे कविना काव्यं लिख्यते एतत् कथं भवति शानच् कविना लिख्यमानं काव्यं कविना लिख्यमानं काव्यं सुन्दरं तृतीयं राधया गीतं गीयते राधया गीयमानं गीतं शृण्वन्ति राधया द्वितीयवाक्यं न वदन्तु अहं रसिकाः शृण्वन्ति यद्वदामि यद् न वदामि तदेव कुर्वन्ति तदेव उत्तमगुणः भवतां सर्वेषां द्वितीयवाक्यं न स्पृशन्तु इति अहं वदन् अस्मि द्वितीयवाक्ये एव भवतां श्रद्धा अस्ति राधया गीतं गीयते राधया गीयमानं गीतं तत्रैव अवधानं कुर्वन्तु प्रथमवाक्ये एव गोविन्देन फलं खाद्यते तस्य कथं गोविन्देन फलं खाद्यमाने फलम् एकवचनं फले इति किमर्थम् आगच्छति फलम् एकवचनं गोविन्देन खाद्यमानं फलम् अग्रिमवाक्ये भवतां दृष्टिः गता सा एव समस्या अस्ति यस्य अभ्यासः करणीयः तद्विहाय द्वितीयस्थाने भवतां दृष्टिः गच्छति गणेशेन वस्त्राणि क्रीयन्ते क्रियमाणानि क्रिया पर्यन्तं समानं भवति मानानि वस्त्राणि बहुवचने अस्ति अतः मानानि वस्त्राणि क्रियमाणानि वस्त्राणि भवतां सर्वेषां समाप्तं चेत् म्यूट् कुर्वन्तु धन्यवादः गणेशेन क्रियमाणानि वस्त्राणि अत्र क्रिया इति ह्रस्वं लिखन्ति चेत् चेयबडुतुन्न इति भवति
క్రియతే అంటే కొనబడుతున్నది. అనయోः मध्ये लघुभेदः अस्ति. जागरूकतया गणेशेन क्रियमाणानि वस्त्राणि. रामेण पाठः पठ्यते. पठ्यमानः पठ्यमानानि पाठः पठ्यमानः रामेण पठ्यमानः पठ्यमानानि రామేణ పఠ్యమానః పాఠః. కర్మపదాన్ని అనుసరించి క్రియాపదములో ఏకవచనం, ద్వివచనం, పుంలింగం, స్త్రీలింగం, నపుంసకలింగ వ్యవస్థలను ఆలోచించుకోవాలి. రాముడు ఏవైనా పర్వాలేదు, కర్తృపదం ఏదైనా కానీ ఇక్కడ కర్మపదం వాటిని ఆశ్రయించి ఉంటుంది. పాఠః పుంలింగ ఏకవచనం, అతః పఠ్యమానః పాఠః. వస్త్రాణి క్రియమాణాని వస్త్రాణి. ఫలం ఖాద్యమానం ఫలం. గీతం గీయమానం గీతం. అగ్రే కథా అస్తి లిఖ్యతే లిఖ్యమానా కథా. అహం యదా వదామి कृपया मम कृते अवसरं यच्छन्तु. सर्वे भवन्तः विद्वांसः, अहम् अङ्गीकरोमि. अहं यदा वदामि तदानीमेव भवन्तः वदन्ति चेत् कथम्? अग्रे षष्ठं वाक्यं पश्यन्तु. आनन्देन कथा लिख्यते. एतस्य कथं भवति प्रयोगः? आनन्देन लिख्यमानं कथां. लिख्यमानां कथां. अस्ति भगिनि. अनुस्वारः कुत्र अस्ति? वाक्ये अस्ति वा अनुस्वारः? लिख्यमाना कथा इति स्त्रीलिङ्गं खलु. आम्, लिख्यमाना पुस्तके कथा. तद् दृष्ट्वा पठामः. नूतनं किमर्थं योजयन्ति भवन्तः? कथा एकमेव अस्ति, अनुस्वारः नास्ति तत्र. द्विवचनं नास्ति. आम् महोदय, द्वितीयविभक्ति. मया कार्यं क्रियते. मया क्रियमाणं मया क्रियमाणं कार्यं. बालिकया ग्रन्थः पठ्यते. बालिकया ग्रन्थः बालिकया पठ्यमानः ग्रन्थः. भवता कार्यं क्रियते. भवता क्रियमाणं कार्यं. भवता क्रियमाणं क्रियमाणः कार्यं कस्यापि हानिः नास्ति. रमादेवी भगिनी, अहम् उक्तवान् द्वितीयवाक्ये भवती दृष्टिं न स्थापयतु इति. ఏం మహోదయ? రెండవ వాక్యంలోకి ఎందుకు అని ఆలోచిస్తున్నారు? మొదటి వాక్యంలోనే కదా అభ్యాసం జరుగుతుంది మనది. అస్తు మహోదయ. భవతా క్రియమాణः కార్యం మహోదయ. क्रियमाणं कार्यं नपुंसकलिङ्गे अस्ति. क्रियमाणः इति पुंलिङ्गे कथं भवति? अस्तु महोदय. भवता क्रियमाणं कार्यं. अतः प्रथमं यत्र अभ्यासः अस्ति तत्रैव अवधानं कुर्वन्तु कृपया. अस्तु महोदय, धन्यवादः. अवधानं कुर्वन्ति चेत् एतदपि गच्छति तदपि गच्छति. दुष्टैः सज्जनाः निन्द्यन्ते. दुष्टैः निन्द्यमानाः सज्जनाः. लिख्यमानानि सज्जनाः महोदय. पुंलिङ्गलो ఉంటే నిద్యమానాని అంటారేంటమ్మా? निन्द्यमानाः सज्जनाः. दुष्टैः निन्द्यमानाः सज्जनाः इति वाक्यम्. सज्जना. इदानीं वाक्यद्वयं योजयामः. प्रथमवाक्ये यद्यपि कर्मपदं प्रथमाविभक्तौ भवति, किन्तु द्वितीयवाक्ये तत् कर्तृरूपेण वा कर्मरूपेण वा तृतीयसाधनरूपेण वा भिन्नभिन्नरूपेण अस्माभिः स्वीक्रियते. तदनुसारं तत्र विभक्तिपरिवर्तनं भवति. जनाः पठितुम् उत्सहन्ते. किं पठितुं? काव्यम्. अत्र काव्यं द्वितीयविभक्तौ एव भवति. अतः प्रथमं वाक्यं किं कृतवन्तः वयं? कविना लिख्यमानं काव्यम्. अत्र प्रथमाविभक्तिः एव, किन्तु द्वितीयवाक्ये यदा योजयामः तद् द्वितीयाविभक्तिं प्राप्नोति. यथा कविना लिख्यमानं काव्यं पठितुं जनाः उत्सहन्ते. कवि చేత రాయబడుతున్న కావ్యాన్ని ద్వితీయ జనాలు చదవడానికి ఉత్సాహపడతారు ఇది వాక్యం. अतः द्वितीयवाक्ये अपि यद्यपि कर्मपदम् उत्सहन्ते इति कर्तरिप्रयोगः द्वितीयवाक्यम्. अतः अत्र विद्यमानं द्वितीयवाक्ये द्वितीयाविभक्तिं प्राप्नोति इति व्यवस्था. మళ్ళీ ఇంకోసారి చెప్తున్నాను. మొదటి వాక్యము కర్మని ప్రయోగము,
అక్కడ కర్మపదం ప్రథమావిభక్తిలోనే ఉంటుంది. కావ్యం, గీతం, ఫలం, వస్త్రాన్ని ఇవన్నీ కూడా ప్రథమావిభక్తిలోనే ఉన్నాయి. ఎందుకని? కర్మని ప్రయోగం. కానీ ఈ వాక్యాన్ని రెండో వాక్యంలోకి చేర్చినప్పుడు లిఖ్యతే అనేది ప్రధాన క్రియాపదము కాదు. రెండవ వాక్యంలో ఉన్నటువంటి లకారము ఉత్సహంతే, శృణ్వంతి, సంతి అనేటువంటివి ముఖ్య క్రియాపదాలు. ఆ క్రియాపదము కర్తరిలో ఉందా కర్మణిలో ఉందా అని ఆలోచించుకొని దాన్ని బట్టి ఈ పదము కర్త అవ్వచ్చు, కర్మ అవ్వచ్చు, స్థానం అవ్వచ్చు సప్తమి విభక్తి, సాధనం తృతీయ విభక్తి అవ్వచ్చు. ఏవో అలా వేరువేరు పదాలు వేరువేరు స్థానాల్ని పొందుతుంది మొదటి వాక్యంలో ఉన్న కర్మపదం. అందుకని రెండో వాక్యం ఏమిటి, దానిలో ఈ పదం ఎటువంటి స్థానము అనేది ఆలోచించుకోవాలి. ఇప్పుడు ఏమవుతుంది, శానచు ప్రత్యయము దాని విశేషమైన కర్మపదము రెండవ వాక్యంతో కలిసినప్పుడు వేరువేరు విభక్తులను పొందుతాయి. ఉదాహరణ, ప్రథమ వాక్యం పశ్యంతు. కవినా కావ్యం లిఖ్యతే, కవినా లిఖ్యమానం కావ్యం అహం పఠితుం ఇచ్చామి ఇది ప్రధాన వాక్యం. కావ్యం పఠితుం ఇచ్చామి, తత్ర కావ్యం का विभक्तिः अस्ति? प्रथम अहं पठितुमिच्छामि, अहं काव्यं पठितुमिच्छामि। द्वितीया विभक्ति एकवचनं। द्वितीया विभक्तिः अस्ति। अतः एतद् वाक्यं यदा योजयामः, कविना लिख्यमानं काव्यम् अहं पठितुमिच्छामि इत्यत्र కావ్యం ద్వితీయ విభక్తిం ప్రాప్నోతి. అందుకని ఇక్కడ రెండు వాక్యాల్లో కూడా ముందర కర్మపదం ప్రథమా విభక్తిలో ఉన్న ఆ తరువాత వాక్యంతో రాసినప్పుడు మారుతున్నది గమనించాలి. ద్వితీయ వాక్యం పశ్యంతు. రాధయ ద్వితీయ వాక్యమపి అహమే వదామి శృణ్వంతు, తృతీయవాక్యతः భవంతः వదంతు. అహం ఏకైకం వదామి, సహ ఏవ వదతు. రాధయా గీతం గీయతే, రసికాः గీతం శృణ్వంతి. తత్ ఇత్యుక్తే గీతం. రసికాः గీతం శృణ్వంతి. कीदृशं गीतं? राधया गीयमानं गीतं योजयामः. राधया गीयमानं गीतं रसिकाः शृण्वन्ति. రాధ చేత పాడుతున్నటువంటి పాడబడుతున్నటువంటి పాటను కళారసికులందరూ వింటున్నారు. ఇది తెలుగు భాషాయాం భావः. एवं क्रमशः एकैकस्य नाम वदामि, सः एव वदतु, अन्ये सर्वे वदन्ति चेत् पुनः क्लेशः. वैष्णवी भगिनी प्रथमं वाक्यं भवती वदतु. गोविन्देन फलं खाद्यते, तस्मिन् बीजानि सन्ति. गोविन्देन तस्मिन् खाद्यमाने फले बीजानि सन्ति. इदानीं सम्यक्. पूर्वमेव वाक्यद्वयं भवन्तः चिन्तयन्ति, अत्रापि गच्छति तत्रापि गच्छति. अतः अहम् उक्तवान् प्रथमम् एकं वाक्यम्, अनन्तरं द्विवाक्यं. गायत्री देवी महोदय भवती वदतु. महोदय एकं संशयं कृपया. महोदय प्रथमवाक्यं कर्मणि अस्ति, तदनन्तरं योजयति चेत् एतत् कर्तरि अभवत् वा महोदय? अहं सर्वं रामायणम् उक्तवान्. रामायणे रामस्य पत्रिका इति पृच्छति. उत्तरं वदामि, शृणोतु. प्रथमवाक्ये शानच् यदा भवति मुख्यं क्रियापदं तद् न भवति. मुख्यं क्रियापदं सर्वदा स्मरन्तु, लकारेषु भवति. उत्सहन्ते, शृण्वन्ति, सन्ति इति लकारयुक्तं पदं. वर्तमाने लट् भू लृट् दशलकाराः सन्ति खलु वाक्ये, तद् मुख्यं क्रियापदम् एकमेव भवति. वाक्यद्वयं यदा योजयामः तदा पूर्वतनवाक्ये यत्किमपि अस्ति तद् क्त्वा ल्यप् शत्रु शानच् रूपेण परिवर्तते. तद् मुख्यक्रियापदं न. मुख्यक्रियापदं किं भवति? लकारेषु भवति. अस्मिन् वाक्यद्वये योजयित्वा शृण्वन्तु इति मुख्यं क्रियापदं. तद् कर्तरि अस्ति वा कर्मणि अस्ति? कर्तरि अस्ति महोदय. उत्सहन्ते कर्तरि अस्ति कर्मणि अस्ति? एवं प्रधानं क्रियापदं तत्. प्रधानक्रियापदानुसारम् अन्यानि सर्वाणि अपि विभक्तिरूपाणि परिवर्तन्ते इति स्मर्तव्यं सर्वदा. अतः द्वितीयं वाक्यं कर्तरि अस्ति. यदि कदाचित् द्वितीयवाक्यं कर्मणि भवितुमर्हति, तादृशप्रयोगाः अपि सन्ति. द्वितीयवाक्यं कर्मणि कर्तरि अस्ति, अतः तत्र कर्मणि प्रथमाविभक्तौ विद्यमानं पदमपि अत्र द्वितीयाविभक्तिं प्राप्नोति.
కవి చేత రాయబడేటువంటి కావ్యాన్ని నేను చదవాలనుకుంటున్నాను. కాళిదాసు చేత రచింపబడినటువంటి కావ్యాన్ని నేను చదవాలనుకుంటున్నాను. ఇప్పుడు రచింపబడినటువంటిది ప్రథమా విభక్తిలో ఉందా, ద్వితీయ విభక్తిలో ఉందా? ద్వితీయకు వచ్చేసింది గురువు. తథా అర్థమైంది. స్పష్టం. ధన్యవాదాలు. ఏతద్వాక్యం అభ్యాసస్య ఆరంభే ఉక్తవాన్. ఇదానీమేవ మొదటి వాక్యాన్ని విశ్లేషణ చేస్తున్నప్పుడు ఇది చెప్పాను. ద్వితీయ వాక్యే విద్యమానం క్రియాపదం యదా కదాపి 5 వాక్యాలను కూడా కలిపి ఒక వాక్యంగా చేయొచ్చు. చేసినప్పుడు ముఖ్య క్రియాపదం ఏ విధంగా ఉంది, దానిలో కర్తృపదం ఏమిటి, దానిలో కర్మపదం ఏమిటి, దాంట్లో సంప్రదాయం ఏమిటి, దాంట్లో పంచమి ఏమిటి, దాంట్లో సప్తమి ఏమిటి అనేది ఆలోచించుకోవాలి. లకారంలో ఉన్న క్రియాపదాన్ని ఆశ్రయించే మిగతా అన్ని విభక్తులు ప్రవర్తిస్తాయి. విశేషణాలు మళ్ళీ దాని విశేషాన్ని అనుసరించి వస్తాయి. కావ్యం అనేటువంటిది మొదటి వాక్యంలో ప్రథమా విభక్తిలో ఉంది కాబట్టి లిఖ్యమానం అనేటువంటిది కూడా ప్రథమలో ఉంది. రెండో వాక్యాన్ని ఎప్పుడైతే కలిపామో అదేమైపోయింది, కావ్యము ద్వితీయ విభక్తికి వెళ్ళిపోయింది. దాని విశేషణం లిఖ్యమానం అనేది కూడా ద్వితీయ విభక్తిలోకి వెళ్ళిపోయింది. అలాగే రెండో వాక్యాన్ని ఇప్పుడు మీరు చెప్పింది మూడవది, గోవిందేన ఫలం ఖాద్యతే. ఫలం అనేటువంటిది ఇక్కడ ప్రథమా విభక్తి. బీజాని సంతి అన్నప్పుడు బీజాలకి ఫలం ఏమైపోయింది, ఆధారం అయ్యింది, స్థానం. ఆధారం సప్తమి విభక్తిలోకి వెళ్ళిపోయింది. పూర్వవాక్యంలో కర్మపదమైనటువంటిది ప్రథమాభక్తిలో ఉన్న ఫలశబ్దము, సంతి అని ఎప్పుడైతే యాడ్ చేశామో ఏమున్నాయి, బీజాలు ఉన్నాయి. బీజాలకి ఫలం ఏమవుతుంది, కర్త అవ్వదు, కర్మ అవ్వదు, సాధనము అవ్వదు, ఆధారం అవుతుంది. కాబట్టి సప్తమి విభక్తి. ఏవం వాక్య వ్యవస్థ అవ్వదు. వాక్యే సర్వదా ప్రధానం భవతి. లట్ లకార్ లట్ ఏవం దశ లకారేషు విద్యమాన క్రియాపదం ముఖ్యం. తదనుసృత్య అన్యపదాన్ని యోజనీయాని భవంతి ఇది వ్యవస్థ. స్పష్టం. గాయత్రీదేవి మహోదయ చతుర్థం వాక్యం. మహోదయ గణేశేన క్రియమానాని వస్త్రాన్ని సుందరాని సంతి. సమ్యక్. అత్ర సుందరాని సంతి ఇది ప్రథమా విభక్తి ఏవ. కర్త వస్త్రమపి ప్రథమాయామేవ अस्ति. प्रथमवाक्येपि प्रथमा, द्वितीयवाक्येपि प्रथमा. किन्तु प्रथमवाक्ये कर्मणि प्रथमा विभक्तिः, द्वितीयवाक्ये कर्तरि प्रथमा विभक्तिः. सः भेदः. గణేశుని చేత కొనబడిన వస్త్రములు చాలా అందముగా ఉన్నాయి, ప్రథమా విభక్తి. అత్ర కర్తరి ప్రథమ, పూర్వవాక్యే కర్మణి ప్రథమ. అనయోः मध्ये भेदः अस्ति. एतत् सर्वम् अस्माभिः विश्लेषणेन ज्ञायते. सम्यक्. अग्रे अस्ति रमादेवी महोदय, भवती वदति वा? आं महोदय, रामेण पाठः पठ्यते तस्मिन् श्लोकाः सन्ति महोदय. రామేణ పాఠः పఠ్యతే కర్మణిలో ప్రథమాలో ఉంది మహోదయ. కర్తరిలో శ్లోకాः సంతి బహువచనంలో ఉంది మహోదయ. శ్లోకాः కుత్ర సంతి? శ్లోకాः పాఠే సంతి. పాఠంలో మహోదయ. రామేణ పఠ్యమానే రామేణ పఠ్యమానే పాఠः పాఠే శ్లోకాः సంతి మహోదయ. एवं वाक्यं सम्यक्. पाठे श्लोकाः सन्ति इति सप्तमी विभक्तिः भवति. यतः श्लोकानाम् आधारः अस्ति पाठः. अस्तु, अग्रे सन्ध्या भगिनी भवती वदतु. नमस्कारः महोदय. आनन्देन कथा लिख्यते तस्यां हास्यरसः अस्ति. आनन्देन लिख्यमानेन कथे हास्यरसः अस्ति. कथा शब्दः कस्मिन् लिङ्गे अस्ति महोदय? कथा शब्दः कस्मिन् लिङ्गे अस्ति? स्त्रीलिङ्गे अस्ति महोदय. हास्यरसः कुत्र अस्ति? कथे अस्ति. कथायाम् अस्ति. इदानीं पुनः वाक्यं वदतु. आनन्देन आनन्देन लिख्यमानायां कथायां हास्यरसः अस्ति. అందులో డౌట్ ఉన్నప్పుడు ఇక్కడ పక్కనే ఉన్న చూడండి, తస్యాం తస్మిన్ అక్కడ విభక్తి పక్కన ఇచ్చేస్తుంది. దాని ప్లేస్లో కథను యాడ్ చేసుకోవాలి. కథాయాం తస్యాం కథాయాం
इति स्यां पदमिव भगिनि। अस्तु कौण्डिन्यमहोदय षष्ठं वाक्यं वदतु भवान्। आनन्देन कथा लिख्यते तत्समाप्तं तस्याम् अस्या सप्तमं मम मया कार्यं क्रियते तस्य विघ्नं न करोतु। मया क्रियमाणस्य कार्येण कार्यस्य विघ्नं ఒకటి ఇంకో దానికి విశేషణం ఉంది క్రియమాణస్య కార్యస్య రెండు షష్ఠిలోనే ఉంటాయి. క్రియమాణस्य कार्यस्य విఘ్నం మా కరోతు. శానచు కర్మపదం రెండు కూడా సమాన విభక్తిలో ఉంటాయి ఈ వాక్యాల్లో. समीचीनं प्रसाद महोदय। आं महोदय। बालिकया ग्रन्थः पठ्यते तस्य नाम अहं न जानामि। बालिकया पठ्यमानस्य ग्रन्थस्य नाम अहं न जानामि। सुन्दरं। कृष्ण महोदय। आं महोदय। भवता कार्यं क्रियते तस्मात् कस्यापि हानिः नास्ति। भवता क्रियमाणात् कार्यात् कस्यापि हानिः नास्ति। सम्यक्। अत्र कार्यं हेतुः कारणंगा చూపిస్తున్నాం కాబట్టి పంచవిభక్తి. హానికి కారణము కార్యము కాదు అని చెప్తున్నాడు, అది వేరే విషయం. అక్కడ పంచమి విభక్తి వచ్చింది. భవతా క్రియమాణాత్ కార్యాత్ కస్యాపి హానిః నాస్తి. సుందరం. రమణమ్మ మహోదయ అంతిమం వాక్యం భవతి వదతు। दुष्टैः सज्जनाः निन्द्यन्ते ते खेदं प्राप्नुवन्ति। दुष्टैः निन्द्यमानाः सज्जनाः खेदं प्राप्नुवन्ति। अत्र समस्या एव नास्ति, सामान्यं वाक्यम्। अत्र कर्मणि प्रथमवाक्ये सज्जनाः कर्मणि प्रथमा, द्वितीयवाक्ये ते खेदं प्राप्नुवन्ति इति कर्तरि प्रथमा, सः भेदः अस्ति। सुन्दरम्। अग्रे पितामहेन कथा कथ्यते सा कुतूहलकरी आसीत्। अन्नपूर्णा भगिनी भवती वदतु। महोदय अहं बहिः अस्मि महोदय। वेदुल सत्यनारायण महोदय भवान् वदतु। वेदुल सत्यनारायण महोदय। अस्तु कुमारी महोदय भवती वदतु। महोदय पितामहेन कथा कथ्यते सा कुतूहलकरी आसीत्। पितामहेन कथ्यमाना कथा कुतूहलकारी आसीत्। कुतूहलकरी आसीत्। सुन्दरं सुन्दरं सम्यक्। श्रीदेवी भगिनी। आं महोदय। शिशुना चाकलेहं खाद्यते तम् एषः बालात् स्वीकृतवान्। पुनः पुनः वदतु, तदेव पठतु। शिशुना बलात् एषः बलात् स्वीकृतवान्। शिशुना నేను చెప్తున్నాను మహోదయ. శిశునా खाद्यमानं चाकलेहं एषः बलात् स्वीकृतवान्। सुन्दरं। शिशुना खाद्यमानं चाकलेहं एषः बलात् स्वीकृतवान्। किन्तु तत्र यदस्ति तदेकवारं पठतु, प्रथमवाक्यं पठतु। शिशुना चाकलेहः खाद्यते। चाकलेहम् इति पठितवती, अतः पृष्टं तावदेव। सम्यक्, उत्तमं। हेमकुमारी महोदये। आं महोदय। तेन फलानि चीयन्ते तानि भवती गृहं नयतु। तेन चीयमानानि फलानि भवती गृहं नयतु। सुन्दरं। भवती गृहं नयतु। उमा महोदये। वक्तुं शक्नोति? वदतु। కృషి అంటే వేరే ఉమా ఎవరైనా ఉన్నారా మోదే? నేనంటే కృషిబలేన కష్టం సహ్యతే తస్య నివారణం కరోతు। కృషిబలేన సహ్యమానస్య కష్టస్య నివారణం కరోతు। सुन्दरं सुन्दरं सम्यक्। अग्रे श्रीफणि महोदय। महोदय याचकेन धनिकः प्रार्थयते तस्य नाम दयारामः।
याचकेन प्रार्थयमानस्य धनिकस्य नाम दयारामः। अत्र प्रार्थयमानस्य इति यकारद्वयं नास्ति, प्रार्थ्यमानस्य प्रार्थ्यमानस्य याचकेन प्रार्थ्यमानस्य धनिकस्य नाम दयारामः समीचीनम्। इदानीं विशेषसूचना, एतद् भावे प्रयोगविषये किञ्चित् उच्यते। पुष्पेण विकस्यमानम् अस्ति, सिंहेन गर्ज्यमानम् अस्ति, लताभिः कम्प्यमानम् अस्ति इत्येवं प्रकारेण भावे अपि शानच् रूपं भवति। उक्तवान् खलु, कर्मणि शानच् भवति, भावे अपि शानच् भवति। नाम अकर्मकधातुभ्यः वयं भावे प्रयोगं कुर्मः। बालः रोदिति, बालेन रुद्यते, पुष्पं विकसति, पुष्पेण विकस्यते इति वयं प्रयोगं पठितवन्तः। तत्रापि शानच् भवति, किन्तु सः भावे शानच् इति वयं वदामः। भावे शानच् इत्युक्ते नपुंसकलिङ्ग एकवचने भवति रूपं। पुष्पेण विकस्यमानम् अस्ति, सिंहेन गर्ज्यमानम् अस्ति, लताभिः कम्प्यमानम् अस्ति इति प्रयोगः भवति। भावे प्रयोगे शानच् प्रयोगः विरलतया भवति, तथापि व्यवस्था अस्ति। तदर्थं पठामः। पुष्पेण विकस्यमानम् अस्ति इत्येवं प्रकारेण भावे अपि शानजन्तरूपाणां प्रयोगः भवति, परन्तु एतादृशप्रयोगाः विरलतया एव दृश्यन्ते। कर्मार्थकशानच् प्रत्ययान्तशब्दाः विशेषणानि भवन्ति। उक्तवान् खलु, एतानि कर्मपदस्य विशेषणानि। गच्छन्, पठन्, लिखन् इति पदानि कर्तुः विशेषणानि। वन्द्यमानः, उच्यमानः, लिख्यमानः इति कर्मपदस्य विशेषणानि भवन्ति। अतः विशेषणस्य नियमः यः अस्ति, यल्लिङ्गं यद्वचनम् इति नियमः अत्र अवश्यम् आश्रयणीयः। तानि विशेष्यस्य लिङ्गं, वचनं, विभक्तिं च अनुसरन्ति। यथा लिङ्गानुसारम् उदाहरणानि पश्यन्तु। छात्रैः अभ्यासः क्रियमाणः अस्ति पुंलिङ्गे, छात्रैः पूजा क्रियमाणा अस्ति स्त्रीलिङ्गे, छात्रैः भोजनं क्रियमाणम् अस्ति। अत्र छात्रशब्दः समानः अस्ति सर्वत्र, किन्तु कर्मपदम् एकत्र पुंलिङ्गे, एकत्र स्त्रीलिङ्गे, एकत्र नपुंसकलिङ्गे अस्ति। अतः शानच् रूपमपि पुंलिङ्गे, स्त्रीलिङ्गे, नपुंसकलिङ्गे च भवति इति व्यवस्था। अग्रे वचनानुसारम् एतद्वयं कर्तरिकर्मणि प्रयोगविषये पठितवन्तः एव, पुनः एकवारं स्मरामः। मया श्लोकः लिख्यमानः अस्ति एकं। यदि अहं श्लोकद्वयं लिखामि तर्हि मया यद्यपि कर्तृपदं समानमस्ति त्रिषु वाक्येषु, किन्तु श्लोकः च लिख्यमानः, श्लोकौ रेण्डु, लिख्यमानौ मूडु, श्लोकाः लिख्यमानाः सन्ति इति बहुवचने प्रयोगः वचनानुसारम्। एवं विभक्त्यनुसारमपि पश्यामः। अस्माभिः ग्रन्थः पठ्यमानः अस्ति, प्रथमा विभक्तिः। इक्कడి నుంచి అన్ని విభక్తిలో చూద్దాం. భవతా మామపి వదతు, విషయం మాం అపి వదతు. కం విషయం? భవతా చింత్యమానం విషయం మామపి వదతు. నీ చేత ఆలోచింపబడుతున్నటువంటి విషయాన్ని నాకు కూడా చెప్పు. ఇది ద్వితీయ. అత్ర మాం అపి వదతు ఇత్యత్ర విషయం कर्मपदं, तस्य विशेषणानि भवन्ति। चिन्त्यमानः विषयः तदपि द्वितीयायां भवति, चिन्त्यमानं विषयम्। अस्माभिः प्राप्यमाणेन धनेन सन्तोष्टव्यम्। अस्माभिः सन्तोषः प्राप्तव्यः अस्ति। केन? धनेन। कीदृशधनेन? यावद् वयं प्राप्नुमः तेन। प्राप्यमाणेन धनेन सन्तोष्टव्यं। मया निर्दिश्यमानाय जनाय भवान् पुस्तकं ददातु। मया जनः निर्दिश्यते, तस्मै पुस्तकं ददातु इति वाक्यद्वयं। तद्वयं योजयामः। मया निर्दिश्यमानाय जनाय पुस्तकं ददातु। तेन सूच्यमानात् आपणात् वस्तूनि आनयतु। भवता निरूप्यमानस्य काव्यस्य नायकः कः? क्रियमाणे कार्ये श्रद्धा आवश्यकी। एवं शानच् प्रयोगः सप्तसु विभक्तिषु अपि भवति, किन्तु तत् कर्मपदं वाक्ये यस्यां विभक्तौ भवति तदनुसारम् अत्र विभक्तिः परिवर्तते इति। అంటే మొదటి క్రియాపదములో కర్మపదము,
రెండవ క్రియాపదముతో యాడ్ చేసినప్పుడు వేరువేరు స్థానాలను పొందుతుంది. ఆ విభక్తిని ప్రకారం దాని విశేషమైనటువంటి షానచ్ ప్రత్యయ రూపం కూడా ఆ విభక్తులను పొందుతుంది. కార్యే సప్తమి అతః క్రియమాణే కార్యే. కావ్యస్య షష్ఠి నిరూప్యమాణం కావ్యం అతః షష్ఠి. ఆపణాత్ వస్తువుని ఆనయతు సూచ్యమన నా చేత ఈ షాపులో తీసుకురా అని చెప్పినప్పుడు ఆ షాపు నుండి నా చేత చెప్పబడినటువంటి సూచించబడిన దుకాణము నుండి ఏవం పంచమి ఏవం అత్ర వ్యవస్థ అస్తి. స్పష్టమస్తి. ఏతావత్పర్యంతం యల్లింగం యద్వచనం యాచ విభక్తి ఇతి నియమः అత్రాపి ప్రవర్తతే. ప్రశ్నः? अस्तु, प्रायः प्रश्नः नास्ति. इदानीम् एतम् अभ्यासं वयं कृत्वा अग्रे गच्छामः. भवता क्रियमाणस्य कार्यस्य फलम् उत्तमं भवति. अस्मिन् वाक्ये शानच् रूपं नास्ति, कर्मणि रूपमस्ति. तस्य विशेष्यमाश्रित्य अत्र वाक्यं लेखनीयं. भवता कार्यं फलम् उत्तमं भवति. क्रियते इत्यस्य क्रियमाणस्य कार्यस्य फलम् उत्तमं भवति इति. अग्रे माधवेन क्षीरं पीयते तत् क्षीरम् उष्णम् अस्ति इति वाक्यं. तस्य कथं परिवर्तनं वदामि? माधवेन पीयमानं क्षीरम् उष्णम् अस्ति. अत्र क्षीरम् इत्यस्य पीयमानम् इति परिवर्तनम्. इदानीम् अहं क्रमशः नामानि वदामि, ते क्रमशः वदन्तु. वेदुल सत्यनारायण महोदय अस्ति वा? श्रीफणि महोदय भवती वदतु. आं महोदय. शङ्करेण डैश् कथा प्रसिद्धा भविष्यति. शङ्करेण लिख्यमाना कथा प्रसिद्धा भविष्यति. सुन्दरं, सम्यक्. अग्रे उमा महोदय भवती वदतु. మహోదయ ముందర ఒకరు చెప్పండి, తర్వాత రెండో వాళ్ళు చెప్పండి. ఇప్పుడు మీరు చెప్పండి. బాలకేన చిత్రే కః విశేషः अस्ति. బాలకేన దృశ్యమానే చిత్రే కః విశేషः अस्ति మహోదయ. उत्तमं, समीचीनं. द्वितीया उमा भगिनी वदतु. तया डैश् ग्रन्थान् विद्यालये स्थापयतु. तया दीयमानान् ग्रन्थान् विद्यालये स्थापयतु. समीचीनं. हेमकुमारी महोदय. श्रीदेवी भगिनी. महोदय. आं महोदय. गीतया डैश् सुभाषितं भवान् जानाति किम्? गीतया उच्यमानं सुभाषितं भवान् जानाति किम्? अन्नपूर्णा भगिनी. आं महोदय. जनन्या पुत्री खिन्ना अस्ति. जनन्या पुत्री प्रेष्यति पुत्री అంతేనా మహోదయ? జనన్య జనన్య ప్రేష్యమానా పుత్రీ ఖిన్నా అస్తి. సుందరం. అగ్రే అస్తి రమణమ్మ మహోదయ భవతి వదతు. दूरदर्शने प्रदर्श्यते इति शब्दस्य प्रदर्श्यमान इति शाणच् प्रत्ययं. चित्रं द्वितीय प्रदर्श्यमानं चित्रम्. अहं न इच्छामि. पूर्णं वाक्यं वदतु एकवारं. दूरदर्शने प्रदर्श्यमानं चित्रम् अहं न इच्छामि. सुन्दरम्. अग्रे राम इति अस्ति. रमादेवी महोदय वा? महोदय अभवत् महोदय. सम्यक्. गायत्री महोदय भवती वदतु. आं महोदय. भक्तैः श्रूयमाना हरिकथा पापं नाशयति. भक्तैः श्रूयमाणा कथा. कौण्डिन्य महोदय. भवतः क्रियमाणेन संस्कृतकार्येण देशसेवा भवति. सुन्दरं, समीचीनं. वैष्णवी महोदय. महोदय. गोविन्देन खाद्यमानानां
फलानाम् उत्पत्तिः कुत्र भवति? सुन्दरं, समीचीनं। शारदा महोदये। वैद्येन स्यूते औषधानि सन्ति। वैद्येन नीयमाने स्यूते औषधानि सन्ति। समीचीनं। वरलक्ष्मी महोदये। भवद्भिः डैश् धनेन कानि कार्याणि साधयितुं शक्यन्ते? भवद्भिः प्राप्यमानेन धनेन कानि कार्याणि साधयितुं शक्यन्ते? समीचीनम्। अनन्तलक्ष्मी महोदये। भवता निर्दिश्यमानात् बालकात् अहं पुस्तकानि स्वीकरोमि। सुन्दरं। भानु महोदये। मया सूच्यमानाय कार्याय भवती समयं ददाति किम्? सुन्दरं। सूच्यमानाय कार्याय उत्तमम्। अग्रे अस्ति मधुसूदन महोदय। महोदय नमस्कारः। बालैः उद्याने तरणतडागः अस्ति। गम्यते इच्छर् महोदय। बालैः गम्यमाने उद्याने तडागाः अस्ति। तडागः ह्रस्वः। महोदय तरणतडागः अर्थं यत्र वयं तरणं कुर्मः तादृश सरोवरः इति स्विम्मिङ्ग् पूल् इत्यस्य तरणतडागः इति शब्दः। अस्तु, एतावता वयं कर्मणि शानच् विषये वयं पठितवन्तः। अग्रिमः पाठः अस्ति भाषणपरिपाटी इति पाठस्य नाम। कृत् प्रत्ययान् वयं पठामः। यथा धातुभ्यः ये धातवः सन्ति तेषां लकाररूपाणि तु सन्ति, वयं जानीमः एव। गच्छति, अगच्छत्, गमिष्यति, गन्ता, गच्छतु, अगमिष्यत्, एतानि तानि सामान्यलकाररूपाणि इति वयं वदामः। तेभ्यः एव धातुभ्यः शब्दरूपाणि निष्पाद्यन्ते कतिचन प्रत्ययानां सहयोगेन। ते प्रत्ययाः कृत् प्रत्ययाः इति नाम। यथा गच्छति इति करोति इति क्रियापदं स्वीकुर्वन्तु, तत्र धातुः अस्ति कृ। कर्ता, कार्यं, कृत्यं, कुर्वन्, कृत्वा, उपकृत्य, एतानि सर्वाणि तस्मात् एकस्मात् एव धातोः विभिन्नानि पदानि निष्पाद्यन्ते। तत्र विद्यमानाः प्रत्ययाः सर्वेपि कृत् प्रत्ययाः। शत्रुप्रत्ययः, शानच् प्रत्ययः, क्त्वा, तुमुल्, ल्यपुल्, यत्, ण्यत्, क्यत्, एते सर्वेपि प्रत्ययाः कृत् प्रत्ययसमूहे भवन्ति। तेषां सर्वेषामपि एकवारं वयम् अग्रिमकक्षायां श्वः सायङ्काले 6:30 वयं मिलामः। तत्र एतं पाठं वयं पठिष्यामः। 16 पाठः अस्ति। अस्तु, भवतु। तर्हि अद्य अत्र वयं कक्षां समापयामः। पुनः श्वः सायङ्काले कक्षा भविष्यति, तत्र वयं मिलामः। धन्यवादः महोदय। धन्यवादः महोदय। निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। शुभरात्रि। धन्यवादाः। धन्यवादः महोदय।